संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने चतुर्थी विभक्ति के अर्थ में कृते शब्द का प्रयोग कैसे करते हैं यह जाना है। इस भाग में हम अस धातु के भूतकाल रूपों का विशेष अभ्यास करेंगे। नमो नमः। पूर्वतनपाठे वयं यथा तथा एतद् अंशं ज्ञातवन्तः। इदानीं तस्य पुनः स्मरणं कुर्मः। बाणः यथा गद्यं लिखति तथा अन्यः न लिखति। यथा रविवर्मा चित्रं लिखति तथा अन्यः न लिखति। भवन्तः वाक्यं वदन्ति वा? वदतु। यथा कुंभकर्णः निद्रां करोति तथा विदिशा करोति। उत्तमम्। यथा माता तथा पुत्री। समीचीनम्। यथा वीणा पाठं पठति तथा सहना पठति। समीचीनम्। यथा गीता गायति तथा रमा न गायति। उत्तमम्। यथा बीजः भवति तथा अंकुरः भवति। समीचीनम्। यथा अनघा हसति तथा अन्यः न हसति। समीचीनम्। यथा बकासुरः खादति तथा अन्यः न खादति। उत्तमम्। यथा नरेशः चित्रं लिखति तथा रमेशः न लिखति। समीचीनम्। कूपी अस्ति वा कूपी? कूपी अस्ति। जलम् अस्ति? नास्ति। कूप्यां जलं नास्ति। प्रातःकाले कूप्यां जलम् आसीत्। प्रातःकाले जलम् आसीत्। अद्य प्रातःकाले वृष्टिः आसीत्। अद्य प्रातःकाले वृष्टिः आसीत्। प्रातःकाले मंदिरे पूजा आसीत्। जवाहरलाल नेहरू प्रधानमंत्री आसीत्। आसीत्। वाक्यं वदन्ति वा भवन्तः? स्वातंत्र्य संग्राम काले कः कः आसीत्? वदन्तु। स्वातंत्र्य संग्राम काले गांधीजी आसीत्। समीचीनम्। स्वातंत्र्य संग्राम काले सुभाष चंद्र बोस आसीत्। उत्तमम्। स्वातंत्र्य संग्राम काले भगत सिंह आसीत्। समीचीनम्। स्वातंत्र्य संग्राम काले झांसी रानी लक्ष्मीबाई। उत्तमम्। स्वातंत्र्य संग्राम काले वल्लभाई पटेल आसीत्। आसीत्। समीचीनम्। स्वातंत्र्य संग्रामकाले चित्तूरु राणी चेन्नम्मा आसीत्। समीचीनम्। स्वातंत्र्य संग्राम काले लोकमान्य तिलक आसीत्। उत्तमम्। स्वातंत्र्य संग्राम काले जवाहरलाल नेहरू आसीत्। समीचीनम्। स्वातंत्र्य संग्राम काले शिवाजी आसीत्। समीचीनम्। आसीत् उपयुज्य कानिचन वाक्यानि वदन्तु। वदतु। कन्याकुमार्यां विवेकानन्दः आसीत्। उत्तमम्। मथुरायां श्रीकृष्णः आसीत्। समीचीनम्। अयोध्यानगरे रामः आसीत्। उत्तमम्। धारानगरे भोजराजः आसीत्। समीचीनम्। उत्पीठिकायां पुस्तकम् आसीत्। समीचीनम्। मदर तेरेसा दयालुः आसीत्। उत्तमम्। गतसप्ताहे मम भ्रातुः विवाहः आसीत्। समीचीनम्। ह्यः मम गृहे पूजा आसीत्। समीचीनम्। विद्यालये वार्षिकोत्सवः आसीत्। उज्जयिन्यां विक्रमः नाम राजा आसीत्। उत्तमम्। भोजराजः आसीत्। जवाहरलाल नेहरू आसीत्। संग्रामकाले महात्मा गांधीजी आसीत्। संग्रामकाले बहुजनाः सैनिकाः आसन्। सैनिकाः आसन्। द्वापरयुगे कौरवाः आसन्। भारते ब्रिटिश जनाः आसन्। आसन् आसीत् आसन्। अहम् एकवचनस्य वाक्यं वदामि, भवन्तः परिवर्तनं कुर्वन्तु। गायकः आसीत्। नायकः आसीत्। कविः आसीत्। पंडितः आसीत्। बालिका आसीत्। महिला आसीत्।
बालकः आसीत् चित्रकारः आसीत् नटः आसीत् नटी आसीत् इदानीं गणद्वयं कुर्मः अत्र एकवचने वदन्ति अत्र बहुवचने परिवर्तनं कुर्वन्ति अत्र एकवचने वदन्ति तत्र बहुवचने परिवर्तनं कुर्वन्ति आरम्भं कुर्मः अत्र वदन्तु मर्कटः आसीत् समीचीनं कविः आसीत् कवयः आसन् मूर्खः आसीत् घटी आसीत् घटयः आसन् नर्तकः आसीत् समीचीनम् इदानीम् आसन् उपयुज्य वाक्यं वदन्ति वा वदन्तु वदतु फले कीटाः आसन् समीचीनं ह्यः मम गृहे फलानि आसन् समीचीनं वृक्षे फलानि आसन् उत्तमं ह्यः मम गृहे अतिथयः आसन् समीचीनं देवालये बहुजनाः आसन् उत्तमं त्रेतायुगे बहु वानराः आसन् समीचीनं गृहे मम भ्रातरः आसन् भ्रातरः आसन् पूर्वं गुरुकुलाः आसन् गुरुकुलानि आसन् पूर्वं गुरुकुलानि आसन् समीचीनं जलाशये मीनाः आसन् उत्तमं वृक्षे वानराः आसन् उत्तमं वने मृगाः आसन् समीचीनम् इदानीम् एकम् अभ्यासं कुर्मः गोविन्दः पूर्वं महाधनिकः आसीत् तस्य गृहे किं किम् आसीत् कानि कानि आसन् पश्यामः अत्र लिखितम् अस्ति गोविन्दस्य गृहे शुनकः आसीत् गोविन्दस्य गृहे सेवकाः आसन् गोविन्दस्य गृहे एतानि सर्वाणि आसन् पूर्वम् आसन् इदानीं किमपि नास्ति सः बहु निर्धनः सः बालकः आसीत् सः सैनिकः आसीत् सा गायिका आसीत् अहं शिशुः आसम् अहं मैसूरुनगरे आसम् अहं गृहिणी अस्मि अहं युवतिः आसम् आसम् वाक्यं वदन्ति वा वदन्तु अहं गतसप्ताहे मैसूरुनगरे आसम् उत्तमम् ह्यः अहं देवालये आसम् समीचीनम् ह्यः अहं ग्रन्थालये आसम् समीचीनम् परह्यः अहं महाराष्ट्रे आसम् उत्तमम् प्रातःकाले अहं गृहे आसम् समीचीनम् अहं प्रातःकाले शालायाम् आसन् समीचीनम् प्रातःकाले अहं देवालये आसम् उत्तमम् गतवर्षे अहम् आपणिकः आसन् समीचीनम् अस धातु के भूतकाल के प्रथम पुरुष और उत्तम पुरुष के रूपों का ज्ञान आपको अभी हुआ होगा। था और थे इस अर्थ में इनका प्रयोग होता है। इदानीम् एकम् अभ्यासं कुर्मः अहं
वर्तमानकाले वाक्यं वदामि, भवन्तः भूतकाले परिवर्तयन्तु। अहं गायिका अस्मि, अहं गायिका आसम्। एवं अहं बालकः अस्मि, अहं चतुरः अस्मि, अहं पंडिता अस्मि, अहं लेखकः अस्मि, अहं युवकः अस्मि, अहं दुष्टः अस्मि। उत्तमम्। इदानीम् अन्यम् अभ्यासं कुर्मः। अहम् एकैकम् उद्दिश्य भवती आसीत्, भवान् आसीत् वदामि, भवन्तः अहम् आसम् वदन्तु। भवती चतुरा आसीत्, अहं चतुरा आसम्। उत्तमम्। भवती बुद्धिमती आसीत्, अहं बुद्धिमती आसम्। उत्तमम्। भवती सुन्दरी आसीत्, अहं सुन्दरी आसम्। समीचीनम्। भवती चटुला आसीत्, अहं चटुला आसम्। उत्तमम्। भवान् शिशुः आसीत्, अहं शिशुः आसम्। समीचीनम्। भवान् चञ्चलः आसीत्, अहं चञ्चलः आसम्। उत्तमम्। भवान् स्थूलः आसीत्, अहं स्थूलः आसम्। समीचीनम्। भवान् नायकः आसीत्, अहं नायकः आसम्। उत्तमम्। अहं शिशुः आसम्, वयं शिशवः आस्म वदन्तु। वयं शिशवः आस्म। अहम् आसं, वयम् आस्म, अहम् आसं, वयम् आस्म। अहं निर्धनः आसम्, वयं निर्धनाः आस्म। अहं पराधीना आसम्, वयं पराधीनाः आस्म। अहं दुःखिता आसम्, वयं दुःखिताः आस्म। अहं निःशक्तः आसम्, वयं निःशक्ताः आस्म। अहं दुर्बलः आसम्, वयं दुर्बलाः आस्म। समीचीनम्। वयम् आस्म। एकैकः वाक्यं वदन्ति वा? वदतु। वयं मूर्खाः आस्म। उत्तमम्। वयं वानराः आस्म। समीचीनम्। वयं निःशक्ताः आस्म। उत्तमम्। वयं चटुलाः आस्म। समीचीनम्। वयं दुष्टाः आस्म। उत्तमम्। वयं मर्कटाः आस्म। उत्तमम्। अस धातु के भूतकाल के सभी रूपों का अभ्यास अब आपको अच्छी तरह से हो गया होगा। अब आप एक दृश्य देखिए जिसमें अस धातु का भूतकाल प्रयुक्त है। वैद्य महोदय, महती उदरवेदना। उदरवेदना वा? शयनं करोतु, परीक्षां करोमि। अत्र वा? न, अत्र वा? किञ्चित् उपरि। अत्र वा? हा, तत्र। ज्ञातम्। उपविशतु। दीर्घं श्वासोच्छ्वासं करोतु। ह्यः उदरवेदना आसीत् वा? न, ह्यः उदरवेदना नासीत्। अहं स्वस्थ एव आसम्। अद्य प्रातः? अद्य प्रातः अपि नासीत्। अपराह्णे प्रारब्धम्।
तदा किं कृतवान् भवान्? मम समीपे काश्चन गुलिकाः आसन्, ताः सर्वाः खादितवान्। कति गुलिकाः? 5 गुलिकाः, ताः सर्वाः खादितवान्। भवादृशाः मूर्खाः पूर्वमपि अत्र आगताः आसन्। जानातु, वैद्यस्य परामर्शं विना औषधसेवनम् अपायकरम्। पुनः कदापि एवं न करोतु। एतद् औषधं स्वीकरोतु। तथैव भवतु। संस्कृतेन संख्याः कथं वक्तव्याः इति पूर्वतनपाठेषु वयं ज्ञातवन्तः स्मः। इदानीं तस्य अभ्यासं कुर्मः। एवं 1 2 3 4 5 6 7 8 9 10। यथा 1 2 3 4 5 6 7 8 9 10। इदानीं संख्यायाः एकम् अभ्यासं कुर्मः। कङ्कतम् अस्ति। 1 कङ्कतम् अस्ति। कार्यानम्। 1 कार्यानम् अस्ति। पुस्तकम्। 1 पुस्तकम् अस्ति। दन्तकूर्चः। 1 दन्तकूर्चः। 1 दन्तकूर्चः। सुधाखण्डः। 1 सुधाखण्डः। दण्डः। 1 दण्डः। चमसः। 1 चमसः। पत्रिका। 1 पत्रिका। 1 पत्रिका। संचिका। 1 संचिका। दूरवाणी। 1 दूरवाणी। कर्तरी। 1 कर्तरी। अंकनी। 1 अंकनी। अहं भिन्न भिन्न शब्दान् वदामि। भवन्तः तत्र 1 1 1 योजयन्तु। बालकः। 1 बालकः। युवकः। 1 युवकः। दण्डदीपः। 1 दण्डदीपः। बालिका। 1 बालिका। मापिका। 1 मापिका। लेखनी। 1 लेखनी। उपनेत्रम्। 1 उपनेत्रम्। कङ्कणम्। 1 कङ्कणम्। मम गृहे एकः बिडालः अस्ति। भवतां गृहे 1 1 1 किं किम् अस्ति वदन्तु। गणेशः वदतु। मम गृहे 1 कार्यानम् अस्ति। उत्तमम्। मम गृहे 1 दूरदर्शनम् अस्ति। समीचीनम्। मम गृहे 1 गणकयन्त्रम् अस्ति। मम गृहे 1 शुनकः अस्ति। उत्तमम्। मम गृहे एकः सुवर्णहारः अस्ति। मम गृहे एकः स्यूतः अस्ति। समीचीनम्। मम गृहे 1 उत्पीठिका अस्ति। उत्तमम्। यह आप जान गए होंगे कि संख्या में भी लिंग भेद है। आगे नपुंसकलिंग शब्द हो तो हम एकम ऐसे एक शब्द का भी नपुंसकलिंग में प्रयोग करते हैं। जैसे एकम पुस्तकम, एकम गृहम। इसी तरह आगे दंडः, ग्रंथः, दर्पणः आदि पुल्लिंग शब्दों का प्रयोग हो तो एक शब्द का भी पुल्लिंग में ही प्रयोग किया जाता है। जैसे एकः दंडः, एकः ग्रंथः।
ठीक उसी तरह आगे स्त्रीलिंग शब्दों का प्रयोग हो तो एक शब्द का भी स्त्रीलिंग में प्रयोग होता है, जैसे एका महिला, एका कूपी। वयम् इदानीम् एकं सुभाषितं शृणुमः। आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च पादं कालक्रमेण च। इदानीं श्रुतस्य सुभाषितस्य तात्पर्यम् एवम् अस्ति। एकः छात्रः संपूर्ण ज्ञानप्राप्तिसमये प्रकारचतुष्टयेन ज्ञानं प्राप्नोति। प्रथमपादभागम् आचार्यात् प्राप्नोति, पुनः पादभागं स्व अध्ययनेन प्राप्नोति, पुनः पादभागं सतीर्थैः सह विचारविनिमयेन चिन्तनेन च प्राप्नोति, पुनः पादभागं कालक्रमेण प्राप्नोति। एवं छात्रः संपूर्णं ज्ञानं प्राप्नोति। इस सुभाषित का अर्थ है कि एक शिष्य अपने शिक्षक से केवल 1/4 भाग विद्या ही प्राप्त करता है, 1/4 स्वबुद्धि से, 1/4 अपने सहपाठियों से और शेष 1/4 कालक्रम से प्राप्त करता है। पूर्वं रायगढ़दुर्गम् आसीत्। शिवाजी महाराजः तस्य पालनं करोति स्म। एका महिला आसीत्, सा प्रतिदिनं क्षीरविक्रयणं करोति स्म। रायगढ़दुर्गस्य अन्तः आगत्य क्षीरविक्रयणं करोति स्म। तस्याः लघुपुत्रः आसीत्। तं गृहे त्यक्त्वा दुर्गस्य अन्तः आगत्य क्षीरविक्रयणं करोति स्म। प्रतिदिनम् अन्धकारात् पूर्वं क्षीरविक्रयणं समाप्य बहिः आगच्छति स्म। एकस्मिन् दिने सा क्षीरं विक्रयणं कुर्वती आसीत्। तदा विलम्बः जातः, अन्धकारः जातः। यदा महिला क्षीरविक्रयणं समाप्य द्वारसमीपम् आगतवती तदा दुर्गस्य द्वारं पिहितम् आसीत्। सा तद्दृष्ट्वा रक्षकभटम् उक्तवती, कृपया द्वारम् उद्घाटयतु, मम शिशुः गृहे अस्ति। रक्षकभटः द्वारम् उद्घाटयितुं निराकृतवान्। पुनः सा महिला प्रार्थितवती। रक्षकभटं सा प्रार्थितवती, कृपया उद्घाटयतु, अहं बहिः गच्छामि, गृहे मम लघु शिशुः अस्ति, तस्मै भोजनं दातव्यम् अस्ति, कृपया उद्घाटयतु। भवान् किमर्थं न उद्घाटयति? सा पृष्टवती। रक्षकभटः उक्तवान्, शिवाजी महाराजस्य सूचना अस्ति, अन्धकारस्य अनन्तरं द्वारस्य उद्घाटनं न करणीयम् इति। तद् श्रुत्वा सा महिला दिग्भ्रान्ता जाता। अहम् इदानीं गृहं कथं गच्छामि? सा तत्रैव मार्गस्य अन्वेषणं कृतवती, सर्वत्र अटितवती। एकत्र दुर्गस्य भित्तिः शिथिला आसीत्। सा महिला भित्तिम् आरूढवती।
पार्श्वे एकः वृक्षः आसीत्। वृक्षस्य शाखां गृहीत्वा कुल्याम् उत्तीर्य सा कथमपि दुर्गात् बहिः आगतवती। अनन्तरदिने शिवाजी महाराजः एतां वार्तां श्रुतवान्। सः तां महिलाम् आहूतवान्। तां सः पृष्टवान्, भवती कथं गतवती? तदा सा उक्तवती, अहं किमपि न जानामि। तदा मम कर्णयोः केवलं मम शिशोः क्रन्दनं श्रूयते स्म। अहं कथमपि दुर्गात् बहिः गतवती। तश्रुत्वा शिवाजी महाराजः सन्तुष्टः अभवत्। तस्यै महिलायै सः पारितोषिकं दत्तवान्। कथायाः अर्थः ज्ञातः? धन्यवादः। नमो नमः। नमो नमः।